राका चन्द्रसमानकान्तिवदना नाकाधिराजस्तुता बुकानामपि कुर्वती सुरधनी निकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सतां एका पुण्यपरम्परा पशुपते प्राकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमा कम्पायास्तटसीम्नि कापि कारुण्यपाथोमयी परामृतरसप्लुता जगति नित्यमंतश्चरी ऋणामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी चराचरजगन्मयीं सकलहृण्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिथामामयीं परापरमयीं सदा दशदिशां निशाहर्मयीं परां सततसन्मयीं परमचिन्मयीं शीलये भवाम्भोदौ नौकां जडिमविपिनी पावकशिखाम् अमात्येन्द्रादीना मधिमुकुटमुत्तं सकलिकां जगत्तापेजोत्स्नाम् अकृतकवचः पञ्झरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगलीं परा विद्या हृद्या श्रितमदनविद्यामरकथा प्रभाला लीला परवशितशूलायुधमना तमः पूरं दूरं चरणनतपौरं न्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे समरविजयकोटी साधकानन्दधाटी मृदुगुणगणमणिपेटी मुख्यकादम्बवाटी मुनिनुत परिपाटी मोहिताजाण्डकोटी परमशिववधूटी पातु मां कामकोटी यस्या वाटी हृदयकमलं कौसुमीयोगभाजां यस्याः पीठी सततशिशिरा श्रीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षि अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहं तत्त्वमहं ता भ्रमयसि कामाक्षि शाश्वती विश्वम् अन्तरसि बहिरपि त्वम् जन्तुततेरन्तकान्तकृदहं ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीशिमहिमानं गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ न स्मेरौ सारौ निगमवचसां खण्डितभवा ग्रहोन्मादौ पादौ तव मनसि कामाक्षि कलये जपालक्ष्मीशोणु जनितपरमज्ञाननलिनी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा मनः पूर्वाद्रिम्मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपातो जरमणः वरीवर्तुस्ते मा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले व्याकलहरी चरी चर्तु प्रज्ञा जननि सर्तु स्वैरं जननि मयि कामाक्षि करुणा नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन् वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षिर्न्युत्युतु मयि त्वदपाङ्गपातः अत्यन्तशीतलमतं द्रयतु क्षणार्थम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मितादृतमपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान्मयी कामकोटि कैवल्यदाय करुणारस किङ्कराय कामाक्षिकं दलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवं कराय मातर्नमोऽस्तु परतं त्रिता शङ्कराय संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवीक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति बाणेन पुष्पधनुषपरिकल्प्यमाना परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम् अज्ञातभक्तिरसम प्रसरद्विवेकम् अत्यन्तगर्वमनधीतसमस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव स्पृहयति दृष्टिपातः इन्धानि भवीति होत्र निवहे कर्मोगचण्डानिला प्रौढिं न बहुलीकृतिनिपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिवा श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः कर्पूरैरमृतांशुभिर्जननिते कान्त्यैश्च चन्द्रातपैः मुक्ताहारगणैः मृणालवलयैर्मुग्धस्मितश्रीरियं श्रीकांजीपुरनायिके समतया संस्तूयते सज्जनैः तत्तदृङ्मतापशान्तिनिधये किं देवि मं दायते चेतशीतलयं तु न पशुपते रानन्दजीवातवो नम्राणां नयनाध्वसीमसु शरच्चन्द्रातपोपाक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः चेतशीतलयन्तु नः पशुपते रानन्दजीवातवो नम्राणां नयनाद्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकरस्त्वान् मन्दाः साङ्कुराः सूतिस्वेतिमकन्दलस्य वसति श्रृङ्गारसारश्रियः पूति सूक्ति पूतिसूक्तिझरी रसस्य लहरी कारुण्यपाथो नितेः वाटी काचन कौसुमी मधुरिम साम्राज्यलक्ष्म्यास्तव श्रीकामाक्षी ममास्तु मङ्गलकरी हासप्रभा चातुरी क्रीडालोलकृपासरोरुहमुखे सौन्धाङ्गणेभ्यः कवि श्रीणिवाक्परिपाटिकामृतझरि सूते गृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसिते ज्योतिषगणेभ्यो नमः कवित्वश्रीमि श्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तः करणशरणौ मन्दशरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ सर्वस्मादपि च परयोर्मुक्तिकरयोः न कश्रीभिर्जोस्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतीनां मनोवास्तव्याभ्याम् मधतिमिरभ्यां नखरु च निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते यशस्सूते मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रधयते सतां पाशग्रन्थीं शिथिलयति किं किं न कुरु प्रपन्ने कामाक्षाः प्रणतिपरिपाटी चरणयो मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशाम् प्रधत्ते कामाक्ष्याः शरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दाकवयतां परिपाकं धत्ते परिमलवती सूक्तिनळिनी भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनिकम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परमशिवमयि पाशच्छेदहस्ते नमस्ते